पश्यन्तु संस्कृतभाषायाः अर्जनं कथं भवति। श्रवणकौशलस्य विकासेन सह संस्कृतभाषा अर्जनं सम्बन्धितः भवति। इत्युक्ते अस्माकं श्रवणकौशलस्य विकासः यथा यथा भवति तथैव अस्माकं संस्कृतभाषा विकासः सर्वदा भवति। यथा अन्यभाषाः सन्ति, पश्यन्तु अन्यभाषा कथं भवति। परिवेशात् शृणुमः, परिवारात् शृणुमः, समाजात् शृणुमः। मातृभाषा ओडियाभाषां पश्यन्तु। ओडियाभाषा वयं बाल्यात् एव वयं गृहपरिवेशात् शृणुमः एव, अतः तदर्थं तथा कष्टं न भवति। किन्तु संस्कृतभाषा किं भवति, परिवारजनाः न वदन्ति। हिन्दीभाषा अर्जनं कथं भवति, तदर्थं वयं पुस्तकानि न पठामः। प्रारम्भिकसमये टीवी पश्यामः, कार्टून् पश्यामः, चलचित्राणि पश्यामः, ततः एव अस्माकं हिन्दीभाषा दक्षता वृद्धिः भवति। तदेव संस्कृतार्थं तु तथा व्यवस्था नास्ति एव। अतः अस्मिन् क्षेत्रे शिक्षकस्य महत्त्वपूर्णभूमिका भवति एव। नाम संस्कृतभाषा अर्जनाय शिक्षकस्य महत्त्वपूर्णभूमिका भवति। यतोहि परिवेशे अपि जनाः वार्तालापं न कुर्वन्ति, गृहस्य अपि समस्या तथा एव अस्ति, दूरदर्शनेषु चलचित्रेषु अपि तथा संस्कृतभाषायाः व्यवहारः नास्ति। अतः एतत् किं भवति, श्रवणकौशलेन सह किं भवति, सम्बन्धितः भवति। अतः अत्र शिक्षकस्य दायित्वं महत्त्वपूर्णं भवति। कदाचित् प्रश्नः अपि एवं भवितुम् अर्हति, संस्कृतभाषा भाषा अर्जनाय कस्य भूमिका महत्त्वपूर्णं भवति। तस्मिन् स्थाने वक्तुं पारयामः शिक्षकस्य इति। यतोहि शिक्षकः यावत् भाषायाः प्रयोगं करिष्यति तावत् छात्राणां भाषा नाम मुखे आगमिष्यति एव। समाजे परिवारे संस्कृतस्य प्रयोगः नास्ति, अतः विद्यालयस्य पुनश्च शिक्षकस्य भूमिका महत्त्वपूर्णं भवति। नाम समाजे तु जनाः वार्तालापं न कुर्वन्ति, वयं पश्यामः कुत्रापि तथा व्यवस्था नास्ति। यत्र संस्कृतः एव परिवेशः अस्ति, अथवा कस्यचित् परिवारे अपि तथा व्यवस्था नास्ति यत् परिवारजनाः संस्कृतेन वार्तालापं कुर्वन्ति। अतः अस्माकं सर्वदा तत्र ध्यानं भवेत् यत् विद्यालयस्य परिवेशः अस्ति, इत्युक्ते तत्र संस्कृतकक्षापरिवेशः अधिकाधिकसंस्कृतमयः भवेत्। पुनश्च शिक्षकः अपि अधिकाधिकसंस्कृतस्य प्रयोगं कुर्यात्, येन छात्राणां संस्कृतभाषा विकासविषये संस्कृतभाषा अर्जनम् अपि भविष्यति एव। इत्युक्ते संस्कृतभाषा अर्जनाय तत्र सोपानद्वयमेव। शिक्षकः विद्यालये मुख्यस्तम्भः एव। यथा अन्यभाषा अर्जनार्थं परिवार पुनश्च समाजस्य मुख्यभूमिका अस्ति, तथैव संस्कृतभाषार्थं मुख्यभूमिका द्वयं भवति। एकं भवति शिक्षकः, द्वितीयं भवति विद्यालयः। तथैव परवर्तिबिन्दुः अस्ति, अधिगमविषये अत्र उल्लिखितः अस्ति। भाषणेन लेखनेन सह अधिगमः सम्बन्धितः भवति। यद् अस्माकं भाषणं भवति पुनश्च लेखनम्, एतत् कार्ये एतत् कौशलयोः क्षेत्रे यदि अस्माकं दक्षता भवति तर्हि वयं वक्तुं पारयामः यत् तस्य भाषा अधिगमः अपि अभवत्। यतोहि अधिगमः भाषाधिगमः कथं भवति, नाम व्याकरणसम्बन्धिज्ञानस्य आवश्यकं भवति। यदि कश्चन सम्यक् रूपेण भाषां वक्तुं समर्थः भवति, सम्यक् रूपेण अपि लेखितुमपि सः शक्नोति, तर्हि तस्य भाषा अधिगमः अभवत् इति वयं वक्तुं शक्नुमः एव। अतः भाषणेन लेखनेन सह अधिगमस्य सम्बन्धः भवति। अग्रे अपि चर्चां कुर्मः अधिगमः इत्युक्ते किं, पुनश्च अधिगमस्य भाषा अधिगमस्य अर्थं किम् अस्ति, एतेषु विषयेषु अपि चर्चामपि कुर्मः एव। परमस्ति एव तथैव एकं वाक्यमपि अस्ति, चाणक्यस्य एकं वाक्यं, मुखं भाषणं विद्याप्रमाणम्। इत्युक्ते यदि अस्माकं भाषणं मुखे यदि अस्ति, नाम अस्माकं मुखे यदि भाषा अस्ति तर्हि सः ज्ञानी अस्ति इति वक्तुमपि पारयामः। यतोहि बहु कठिनपरीक्षासु वयं पश्यामः एव, तत्र अन्तिमं सोपानम् इत्युक्ते अन्तिमपरीक्षा भवति अस्माकं मौखिकपरीक्षा, इत्युक्ते इण्टर्व्यू भवति। भवतः मुखे कियत् भाषा अस्ति, भवतः ज्ञानं कियत् अस्ति, एतत् सर्वस्य एतेषां मूल्याङ्कनं भाषणेन एव भवति। अतः एतत् चाणक्यस्य वाक्यमपि महत्त्वपूर्णमस्ति, एतदपि किञ्चित् स्मरणे स्थापयन्तु एव। अतः संस्कृतभाषायाः अधिगमः कदा अभवत् इति वक्तुं पारयामः यदि सः लेखने अथवा भाषणे यदि क्षमः भवति चेत्। परवर्ती अग्रे पश्यामः। संस्कृतभाषायाः भाषासम्बन्धी परिभाषाम् एकवारं पश्यन्तु। भाषाशब्दः संस्कृतभाषायाः भास् धातुतो निष्पन्नः भवति। ये केऽपि संस्कृतछात्राः सन्ति ते जानन्ति एव। भाषाशब्दस्य उत्पत्तिः कथं जायते, नाम संस्कृतभाषायाः भास् धातुतः एव एतस्य निष्पन्नः भवति। भाष्यते अनया इति भाषा। भाष्यते नाम सर्वदा चलति, यः वदति तदेव चलति। भाष्यते अनया इति भाषा। भावविनिमयार्थं भाषायाः आवश्यकता अस्ति। भावम् अस्माकं मनसि यद् अस्ति तस्य प्रकाशनार्थं, भावविनिमयार्थं कस्य आवश्यकता भवति, भाषायाः आवश्यकता भवति। अत्यन्तं महत्त्वपूर्णबिन्दुः अस्ति। भावविनिमयार्थं भाषायाः अत्यन्त आवश्यकं भवति एव।
यथा वयं यत्किमपि चिन्तयामः तस्य परिप्रकाशनं कथं कुर्मः एव, तस्य परिप्रकाशनार्थमेव भाषा आवश्यकी अस्ति। वयं सम्पूर्णरूपेण वयं गणितविषये दक्षः, किन्तु तस्य प्रकाशनं कथं कुर्मः, अथवा कश्चन विज्ञानविषये दक्षः अस्ति, किन्तु तस्य प्रकाशनं कथं करिष्यति, तदर्थं भाषा आवश्यकी भवति एव। प्लाटो मतानुसारं चिन्तनं भाषयोः मध्ये सामान्य पार्थक्यः अस्ति। प्लाटो कश्चन पाश्चात्य मनोवैज्ञानिकः अस्ति एव, तस्य कथनानुसारं भवति चिन्तनं पुनश्च भाषयोः उभयोः मध्ये सामान्य पार्थक्यः अस्ति। चिन्तनं किम् अस्ति एकवारम् अवगच्छन्तु। चिन्तनं भवति आत्मनः निरववार्तालापः। चिन्तनं वयं कुर्मः, वयं चिन्तयन्तु श्वः भवन्तः पुरीं गमिष्यन्ति, भवन्तः श्वः पुरीं गमिष्यन्ति, तदर्थं चिन्तनं कुर्वन्ति। चिन्तनं कुर्वन्ति नाम मम प्रातः 5 वादने मम जागरणं भवेत्, तदुपरान्त 6 वादनाभ्यन्तरे स्नानशौचादिकार्यं समाप्तं भवेत्, तत् सर्वं चिन्तनं कुर्वन्ति। तदुपरान्त 7 वादने यानम् अस्ति, अतः 6:30 वादनपर्यन्तं मम रेलस्थानकं प्राप्तिः भवेत्। एवं सर्वं भवन्तः चिन्तनं मनसि कुर्वन्ति। अनन्तरं पुरीं गमिष्यामि, तत्र जगन्नाथस्य दर्शनं करिष्यामि, समुद्रस्य समीपे अपि समुद्रकूले अपि भ्रमणं करिष्यामि, एतत् भवन्तः चिन्तयन्ति। इदानीं चिन्तनात् परं गृहे अपि वदन्ति मम श्वः पुरीगमनम् अस्ति इति, तदेव भवति भाषा। न मनसि यदा चिन्तनं कुर्वन्ति तदा भाषायाः आवश्यकता नास्ति, किन्तु तदेव यदा भवन्तः अन्येषां पुरतः उपस्थापयन्ति, स्वस्य भावं प्रकाशयन्ति, तदा एव भाषायाः आवश्यकता भवति एव। इत्युक्ते चिन्तनं भवति आत्मनः निरववार्तालापः। इत्युक्ते वयं मनसि यद् स्थापयामः, वयं यत् चिन्तनं कुर्मः तदेव भवति आत्मनः निरववार्तालापः। किन्तु समानरूपेण यदा वयं तद् मुखे वयम् आनयामः तदेव भवति अस्माकं भाषा इति। कदाचित् केचन जनाः दूरवाणीं कृत्वा पृच्छन्ति नाम CHD निमित्तं कथं सिद्धता करणीया, किं पुस्तकम् अस्माकं कानि पुस्तकानि पठनीयानि, एतेषु विषयेषु पृच्छन्ति एव। अतः प्रारम्भिकसमये वयं किं कुर्मः, अस्माकं विषये वयं चिन्तयामः CHD निमित्तं किं पठनीयं, कस्य पुस्तकस्य अवलोकनं करणीयम्, एतेषु विषयेषु वयं प्रारम्भिकसमये चिन्तनं कुर्मः, अनन्तरं तद् भाषारूपेण तत् प्रकाशनं कुर्मः, तदेव भवति भाषा एव। इतोपि किञ्चित् पश्यामः। चोम्स्की महोदय अनुसारं भाषार्जनं बालकानां जन्मजातं भवति। भाषार्जनं किम् अस्ति, बालकानां जन्मजातम् अस्ति। जन्मतः एव ते भाषां स्वीकृत्य एव जन्मग्रहणं कुर्वन्ति। यथा पश्यन्तु, कश्चन बालः अस्ति अथवा कश्चन शिशुः अस्ति, स बाल्यात् एव किं करोति, यथा उदाहरणम् अभिमन्युः नयतु। अभिमन्युः मातृगर्भे एव यदा आसीत् तदा एव स भाषार्जनं कृतवान्, तदा एव स विद्याग्रहणं कृतवान् एव। प्रह्लादः अपि तथैव आसीत्, ध्रुवः अपि तथैव आसीत्। एते बालाः कीदृशाः आसन् इत्युक्ते गर्भात् एव ते भाषां स्वीकृतवन्तः। भाषा अर्जनं तेषां गर्भावस्थायाम् एव अभवत्। भाषा एका एतादृशी व्यवस्था अस्ति यत् अचेतनावस्थायामपि वयं स्वीकुर्मः एव। अस्तु, चोम्स्की महोदय अनुसारं किम् अस्ति, भाषार्जनं बालकानां जन्मजातं भवति एव। तथैव वैगोस्टिक् महोदयानुसारं भवति बालकभाषा समाजात् परिवेशात् अर्जनं कुर्वन्ति। इत्युक्ते ये बालाः सन्ति ते भाषां कुतः अर्जनं कुर्वन्ति, समाजात् कुर्वन्ति, परिवेशात् अपि कुर्वन्ति। समाजे इत्युक्ते के भवन्ति, पितरौ भ्रातरः भगिन्यः, अन्ये सर्वे एव तत्र परिवेशे सर्वे आगच्छन्ति। समाजे अपि तथैव सर्वे सन्ति एव। सर्वस्मात् एव सः किं करोति, एव भाषाम् अधिग्रहणं करोति। मित्राणि, केषुचित् स्थानेषु अधिग्रहणम् इति शब्दस्य अपि प्रयोगं करोमि। अधिग्रहणस्य अपि अर्थः समानः एव अस्ति, अर्जनम् इति। पुस्तकेषु तथैव अधिग्रहण इति शब्दस्य प्रयोगं भवति। अधिग्रहणशब्दस्य अर्थं भवति अर्जनमेव। चोम्स्की महोदय अनुसारं तत्र नियमः भवति भाषार्जनं बालकानां जन्मजातगुणः अस्ति। पुनश्च वैगोस्टिक् महोदयस्य मतानुसारं भवति बालकः भाषां समाजात् परिवेशात् एव अर्जनं करोति एव। इतोपि भाषार्जनस्य कानि सोपानानि सन्ति। अनुकरणद्वारा वयं भाषाधिग्रहणं कर्तुं शक्नुमः, इत्युक्ते भाषा अर्जनं कर्तुं शक्नुमः। यथा अहं वदामि, अहं यदा भाषायाम् एव अथवा भाषया यदा सम्भाषणं प्रारब्धवान्, तदा अहं यत्र कुत्रापि संस्कृतकार्यक्रमं प्रति गच्छन् आसम्। तत्र अहं केवलं तत्र वक्ता यथा वदति तथैव अहम् अभिनयं कृतवान्, अनुकरणं कृतवान्। अनन्तरम् इदानीं तथैव भाषा अस्ति एव। अन्य बालाः अपि विद्यालये शिक्षकः यथा वदति तस्यापि मिमिक्री कुर्वन्ति इत्युक्ते अनुकरणं कुर्वन्ति। वयमपि नाम अस्माकं बाल्यकाले तथैव कृतवन्तः एव, तदेव अस्ति अनुकरणमेव। मातरौ अथवा माता पिता अथवा भ्राता भगिनी ज्येष्ठजनाः यथा भाषां वदन्ति
तस्य अनुकरणं सः करोति, शिक्षकस्य अनुकरणं करोति, एतदस्ति एव अनुकरणमेव। द्वितीयः अस्ति अभ्यासः। नाम भाषार्जनार्थं किम् आवश्यकं प्रारम्भिकसमये? अनुकरणमेकम्। अनुकरणेन वयं भाषा अर्जयितुं शक्नुमः। अभ्यासेन अपि वारं वारं तं भाषाम् अभ्यासकरणेन अपि तदेव भाषा अस्माकं मुखे आगच्छति। पुनश्च पुनरावृत्ति इतोपि सहजात। सहजात इत्युक्ते जन्मजात। जन्मजात अपि भाषा नाम बाल्यकाले यदा वयं भवामः जन्मात् एव वयं सामान्यरूपेण लघु लघु वाक्यानि अपि मातृगर्भे स्थित्वा अपि बालाः अचेतन अवस्थायामपि शृण्वन्ति। तेन अपि भाषा अर्जनं भवति एव। परवर्ती बिन्दुं पश्यामः। भाषा भावविनिमयस्य माध्यमः भवति, येन वयम् अस्माकं चिन्तनं प्रकाशयामः। अस्माकं भाषा किमस्ति? भावविनिमयस्य कश्चन माध्यमः अस्ति। अहं मनसि यत् चिन्तयामि तदेव भवतां पुरस्तात् प्रकाशनं करोमि, तदेव अस्ति भाषा। यथा मध्ये मध्ये एकमेकम् उदाहरणं स्थापयामि, तद् केवलम् अहं मनसि चिन्तयामि चेत् तद् भाषा न भवति। यदा प्रकाशनं करोमि तदेव किं भवति? भाषा भवति एव। अस्माकं भावविनिमयार्थं भाषा अत्यन्तः आवश्यकः भवति एव। तदर्थं वयं कथितध्वनिं व्यवहरामः। इत्युक्ते मनसि यत् चिन्तयामः, इदानीं चिन्तयन्तु ऐस् क्रीम् वयं दृष्टवन्तः, ग्रीष्मकालः अस्ति, मार्गे गच्छामः, मार्गे ऐस् क्रीम् दृष्टवन्तः। इदानीम् ऐस् क्रीम् दृष्ट्वा किम् इच्छा भवति? एव ऐस् क्रीम् खादितुम् इच्छा भवति। इदानीम् ऐस् क्रीम् यदा मनसि यत् चिन्तनम् अस्ति तदेव नीत्वा यदि आपणिकस्य समीपं गच्छामः, तत्र यः मालिकः भवति तस्य समीपं यदि वयं गच्छामः, तदा तु सः साक्षात् एव ऐस् क्रीम् न दास्यति। तदर्थं वयं भाषया वदामः एव। किं वदामः? महोदय ऐस् क्रीम् आवश्यकम्। अनन्तरं सः पुनः पृच्छति तस्य किं फ्लेवर् इत्यादिकम् आवश्यकम्। अनन्तरं वयं वदामः चाक्लेट् अथवा भेनिला इत्यादि विषये। अनन्तरं सः एव किं भवति? ऐस् क्रीम् ददाति धनं नीत्वा। तथैव भाषा किमस्ति? अस्माकं भावविनिमयस्य। यद् मनसि चिन्तयामः, अस्माकं भावप्रदानं कुर्मः चेत् पुनश्च सः अपि तस्य भावं प्रदानं करोति। अनेन किं भवति? समाजे जनानां स्थितिः चिरस्थायी भवति। अस्तु, अग्रे पश्यामः। नाम भाषायाः व्यवहारं कथं भवति? किमर्थं भवति इत्युक्ते भावविनिमयार्थम् एव वयम् अस्माकम् अथवा चिन्तनस्य प्रकाशनार्थं वयं भाषायाः व्यवहारं कुर्मः। कदाचित् तद् कथितध्वनिः भवति, कदाचित् तद् वर्णात्मक लेखनं भवति। अस्माकं भावविनिमयार्थं मार्गद्वयमस्ति। एकमस्ति कथितध्वनिः, अन्यमेकमस्ति वर्णात्मकलेखनं। केषुचित् स्थानेषु वयम् अभिनयेन अपि वदामः, यथा विद्यालये वयं वदामः साङ्केतिकभाषायाः प्रयोगं भवति तत्र भवत्येव। अग्रे पश्यामः। भाषा अपि व्यक्तित्वस्य विकासगठनम् अस्माकं परिचय सामाजिकसंस्कृतेः परिचयं भवति। यथा ओडियाभाषा एकं वाक्यम् अस्ति, कहि जानिले पच्चा चिंगुड़ी मध्य जणे बिकी पारिब। कथनस्य अभिप्रायः एवम् अस्ति, नाम यस्य भाषा यथा नाम सुदृढा अस्ति, यः भाषायां यथा दक्षतावान् अस्ति, दक्षः अस्ति, तस्य व्यक्तित्वस्य विकासः तथा भवति एव। ओडिया भाषायां अपि एकं वाक्यमस्ति, मातृभूमि मातृभाषा प्रति याहृते प्रेम जाहृते जन्मी नहीं, ताकू जदि आम ज्ञानी गुणरे गणिबा अज्ञानी रहिबा काई। कथनस्य अभिप्रायः एवम् अस्ति, यदि नाम भाषायाः विकास विषये अत्र उल्लिखितः अस्ति, मातृभाषां प्रति यस्य तथा इच्छा न भवति, तं यदि वयं ज्ञानीजनं रूपेण यदि गणनां कुर्मः चेत् अज्ञानिनां संख्या वा कुतः आगमिष्यति, अज्ञानिनः कुतः आगमिष्यति। कथनस्य अभिप्रायः अस्ति, यः यावत् ज्ञानी अस्ति, यः यावत् नाम उत्तम व्यक्तित्ववान् अस्ति, यथा ज्येष्ठजनानां भाषणशैलीं पश्यन्तु, ये भारतस्य विशिष्टव्यक्तित्वजनाः सन्ति, यथा APJ अब्दुल् कलां भवतु, स्वामी विवेकानन्दं पश्यन्तु, तेषां भाषणशैली कथम् अस्ति, भाषा कियत् तेषां मुखे आसीत्, तेन एव तेषां किं भवति, व्यक्तित्वस्य विकासं भवति, व्यक्तित्वस्य गठनं भवति। नाम भाषाद्वारा एव अस्माकं परिचयः अपि समाजे तथैव भवति। यदि वयं अपभ्रंशभाषाणां प्रयोगं कुर्मः अथवा अपशब्दानां यदि वयं प्रयोगं कुर्मः, यत् ओडिया भाषा भवति गाळि इति, यदि तेषां प्रयोगं यदि वयं कुर्मः एव, तेन किं भवति, समाजे अपि अस्माकं तथा परिचयः आगच्छति, सः तादृशजनः अस्ति इति। अतः भाषाद्वारा किं भवति, व्यक्तित्वस्य विकासं भवति, व्यक्तित्वस्य गठनं भवति, अस्माकं समाजे परिचयः अपि आगच्छति एव, सामाजिकसांस्कृतिकपरिचयमपि भाषाद्वारा एव प्राप्तं भवति एव। परवर्ती अस्ति एव भाषायाः रूपद्वयम् अस्ति। भाषया यदि पश्यामः चेत् तत्र केषुचित् स्थानेषु रूपत्रयम् इति अपि लिखितं भवति, किन्तु अधिकाधिकस्थाने भाषायाः रूपद्वयं भवति। एकमस्ति मौखिकम्, अन्यमेकं भवति लिखितं। नाम मौखिकम् इत्युक्ते यद् इदानीम् अहं वदामि, भवन्तः यदि शृण्वन्ति तदेव अस्ति मौखिकं रूपं। यदि भवन्तः यदि कदाचित् दूरवाणीद्वारा यदि वार्तालापं कुर्वन्ति तदपि भवति एव मौखिकं रूपं।
किन्तु लिखितं किमस्ति यद् भवन्तः स्क्रीन् मध्ये पश्यन्ति तदेव अस्ति लिखितं। तथैव यत् भवन्तः खातिकामध्ये इदानीं लिखन्ति चेत् तदपि अस्ति लिखितम्। एतत् सर्वं भवति पुस्तकमध्ये लिखितभाषा अस्ति। शिक्षकस्य मुखात् निर्गता वाणी मित्राणां मुखात् निःसृता वाणी भवतु अथवा किन्तु लिखितभाषा कुत्र भवति नाम यदि कुत्रचित् पुस्तकं वयं पश्यामः चेत् दूरदर्शनेषु न्यूस् पश्यामः चेत् पुनश्च इतोपि संवादपत्रता यदि पठामः चेत् एतत् सर्वम् अस्माकं भवति लिखितभाषा। इतोपि केषुचित् स्थानेषु साङ्केतिकभाषा इत्यपि लिखितं भवति। साङ्केतिकभाषा इत्युक्ते किं सङ्केतरूपेण यद् वदामः यथा हंस यथा मार्गे भवति तत्र उल्लिखितं न भवति अग्रे हंस अस्ति इति तत्र ते केवलमेव हंस इत्यस्य चिह्नं स्थापयन्ति। तथैव मध्ये मध्ये वयं पश्यामः विद्यालयः अस्ति चेत् तत्र एव उल्लिखितं भवति यानं सन्निः चालयन् तत्र स्थापयति एव केवलं बाइक 50 किलोमीटर्स। एवं तु विद्यालयस्य समीपे बाइक 20 किलोमीटर्स कार्स् 20 किलोमीटर एतत् तत्र न लिखति एव कार् इत्यस्य चिह्नं स्थापयति अनन्तरं 20 km इति स्थापयति। अनेनैव ज्ञानं भवति यत् यानस्य वेगः कियत् भवेत् इति। यथा रेलयानं गच्छति चेत् तत्रापि तथैव चिह्नमेव भवति यत् अग्रे रेलयानं गमिष्यति तदर्थं किञ्चित् भवन्तः तत्र अपेक्षां कुर्वन्तु इति। अतः भाषायाः रूपद्वयं भवति मुख्यतः एकं मौखिकम् अन्यमेकमस्ति लिखितं। किन्तु केषुचित् स्थानेषु साङ्केतिकमपि वदन्ति यथा एकः छात्रः यदि लघुसङ्ख्यां गन्तुम् इच्छति चेत् सः केवलं तत्र उत्थाय न वदति अहं मम लघुसङ्ख्यां गमनीयम् इति। सः तस्मिन् स्थाने केवलं वदति केवलम् अङ्गुली दर्शयति एव मम गन्तव्यम् इति। यदि केचन जलं पातुम् इच्छन्ति तस्मिन् स्थानेपि ते केवलं जलकूपीं प्रदर्शयन्ति यत् मम पानीयम् इति। एतत् सर्वमस्ति साङ्केतिकभाषा एव। अग्रे पश्यामः एव इदानीं भाषा भवति सम्पर्कस्थापनस्य माध्यमः अस्ति। यदि सम्पर्कं स्थापनार्थं यदि किमपि आवश्यकं चेत् तदर्थं किम् आवश्यकं भाषा एव आवश्यकी अस्ति। यथा नूतनस्थानेषु वयं गच्छामः तत्र नाम इदानीं चिन्तयन्तु भवन्तः उत्कलीयः इदानीं यदि केरलं प्रति गतवन्तः तत्र तु केरलस्य भाषां भवन्तः न जानन्ति मलयालं भाषा तदर्थं भवन्तः किं कुर्वन्ति तत्र सम्पर्कं स्थापनीयम् अतः भवन्तः तत्र हिन्दीभाषायाः प्रयोगं कुर्वन्ति। अतः भाषा किमस्ति सम्पर्कस्थापनं वर्धयति एव। यथा वयम् अन्यप्रान्तेषु गत्वा संस्कृतम् अधीतवन्तः कदाचित् B.Ed मध्ये तत्र वयं किं कृतवन्तः केवलं तु संस्कृतस्य व्यवहारः तु न आसीत् तथा परिवेशे अतः हिन्दीभाषायाः व्यवहारं कृतवन्तः। तत्रापि नूतनानां मित्राणामपि मित्रैः साकमपि अस्माकं सम्पर्कः भवति। अतः सम्पर्कस्थापनार्थं भाषा अत्यन्तं आवश्यकं भवति एव। संस्कृतेः सभ्यतायाः विकासार्थम् अपि नाम भाषा सहायतां करोति। यदि अस्माकं संस्कृतेः अपि यदि विकासं करणीयमस्ति तदर्थमपि भाषा आवश्यकी अस्ति। पुनश्च यदि परवर्ती समये भाषायाः विविधप्रकाराः सन्ति इत्युक्ते मातृभाषा राष्ट्रभाषा राजभाषा एवं प्रकारेण अस्माकं भाषा त्रिविधं भवति। प्रारम्भिकस्य मातृभाषा मातृगर्भात् एव अवतरणात् परं यां भाषां वयं शृणुमः सा भाषा एव अस्माकं मातृभाषा अस्ति इति वक्तुं शक्नुमः एव। यथा परिवारजनाः यां भाषां नाम यया भाषया स्वस्य सम्पर्कं स्थापयन्ति स्वस्य भावविनिमयं कुर्वन्ति सा भाषा एव अस्माकं मातृभाषा इति वक्तुमपि पारयामः एव। राष्ट्रभाषा एव अस्माकं तु किमपि नास्ति किन्तु राष्ट्रस्य या मुख्यभाषा अस्ति यया भाषया राष्ट्रस्य सर्वाणि कार्याणि चलन्ति सा एव भाषा राष्ट्रभाषा इति वक्तुं शक्नुमः। अस्माकं संविधाने पश्यामः चेत् संविधाने एव संविधानस्य यदा निर्माणम् अभवत् तदा एव सर्वे चिन्तितवन्तः अस्माकं राष्ट्रभाषा किं भवेत् इति। तदापि तस्य निर्मातारः यः आसीत् एव डॉक्टर भीमराव अम्बेडकर सः अपि उक्तवान् भारतस्य राष्ट्रभाषा संस्कृतं भवतु। तदापि केचन जनाः तस्य विरोधं कृतवन्तः। पुनश्च तस्य उक्तिः आसीत् हिन्दीभाषा भवतु। हिन्दीभाषा कृते अपि द्राविडजनाः अपि विरोधं कृतवन्तः। अन्ते हिन्दीभाषाम् अस्माकं देशस्य संघस्य राजभाषारूपेण स्वीकृतः एवं 1949 सेप्टेम्बर् 14 एतस्मिन् दिनाङ्के एव किम् अस्माकं हिन्दीभाषा राजभाषारूपेण एव सर्वकारः स्वीकृतः एव। राजभाषा इत्युक्ते अनया भाषा एव अस्माकं प्रत्येकराजकार्यं प्रचलिष्यति इति। तथैव तदारभ्य अस्माकं संविधाने 343 एव तत् किञ्चित् स्मरणे स्थापयन्तु। 343 एतदस्मि अस्माकं 343 तः 350 पर्यन्तम् अस्माकं किमस्ति इत्युक्ते भाषासम्बन्धी एव नियमः केवलं तत्र उल्लिखितः अस्ति एव। 343 मध्ये एव हिन्दी अस्माकं राष्ट्रभाषा पुनश्च देवनागरी लिपि अस्माकं नाम
संघस्य लिपि इत्यपि तत्र उल्लिखिता अस्ति। पुनश्च 343A मध्ये अपि उल्लिखिता अस्ति यत् आङ्ग्लभाषा अस्माकम् इतोपि काचित् एका नाम राजभाषा अस्ति। सहायिकी राजभाषारूपेण 15 वर्षस्य कृते वयम् एतत् स्वीकृतवन्तः, किन्तु परवर्ती समये नाम 1963 मध्ये इदानीं पर्यन्तं तदारभ्य इदानीं पर्यन्तं वयम् आङ्ग्लभाषां सहायकराजभाषारूपेण व्यवहारं कुर्मः एव। एतदस्माकं भाषासम्बन्धीय नियमानां विषये किञ्चित् ज्ञातव्यमेव। इदानीम् अधिगम इत्युक्ते किं जानीमः, भाषा इत्युक्ते किं ज्ञातवन्तः, संस्कृतभाषार्जनं कथं भवति तदपि ज्ञातवन्तः, संस्कृतभाषा अधिगमः अपि अस्माकं कथं भविष्यति तदपि ज्ञातवन्तः। इदानीम् अधिगम इत्युक्ते किं जानीमः, पुनश्च भाषा अर्जनं कथं भवति, भाषा अधिगमः कथं भवति, उभयोः विषये चर्चां कुर्मः एव। अधिगमः परिस्थितेः सक्रिया प्रतिक्रिया बोधयति इत्युक्ते परिस्थितिः अस्ति काचित् एका परिस्थितिः अस्ति न असम्यक् परिस्थितिः अस्ति, समस्यात्मकपरिस्थितिः अस्ति, तस्मिन् क्षेत्रे सक्रियप्रतिक्रियां बोधयति एव अधिगमः। इत्युक्ते उत्तमं प्रतिक्रियां यः दर्शयति तदेव अस्ति अस्माकं अधिगमः। यथा इदानीं भवन्तः मार्गे पतितवन्तः अथवा भवतः कुत्रचित् गमनकाले भवतः धनस्यूतः चोरी जाता, कश्चन नाम गृहीतवान्, तस्मिन् समये भवान् किं करिष्यति, नाम अन्य कस्यचित् धनस्यूतं भवान् स्वयं चोरयिष्यति चेत् तद् अधिगमः न भवति एव। तस्मिन् स्थाने भवतः कुत्रचित् गमनाय अपि धनं नास्ति, दूरवाणी अपि नास्ति, तस्मिन् स्थाने भवान् किं करोति, तस्मिन् कस्य सहायतां स्वीकरोति, तत् एतत् सर्वं भवति एव अधिगमः एव भवति। इत्युक्ते सक्रियात्मकप्रतिक्रिया एव। यदि तद् निष्क्रियात्मकः भवति, यदि तत् ग्रहणात्मकः न भवति चेत्, असमीचीनं कार्यं भवति चेत् तद् अधिगमः न भवति एव। आजीवनं प्रचल्यमानप्रक्रिया भवति अधिगमः। अधिगमः एका एतादृशी प्रक्रिया अस्ति या खलु आजीवनं प्रचलति। इत्युक्ते जन्मतः समारभ्य मृत्युपर्यन्तम् अधिगमः अस्माकं भवति। प्रत्येकविषये अधिगमः भवति। अद्य वयं यत्किमपि कुर्मः एव, प्रारम्भिकसमये तथा आसन् वा, कदाचित् वयं चिन्तितवन्तः आसन् वा वयमपि CST निमित्तं कदाचित् सिद्धतां करिष्यामः इति। अतः प्रत्येकस्मिन् क्षेत्रे, इत्युक्ते विगतवर्षे अपि ये छात्राः CST परीक्षां दत्तवन्तः, इदानीं तेषां सामान्य अधिगमः अभवत्। यथा प्रश्नः केवलं तद् संस्कृतशिक्षणसम्पर्कात् एव न आगच्छति, संस्कृतशिक्षणपद्धतितः न आगच्छति, कदाचित् प्रश्नः अपि संस्कृतमनोवैज्ञानिकविषयात् अपि आगच्छति। अतः अस्माकम् उभयत्रापि द्रष्टव्यं, पठनीयं, तदेव अभवत् इदानीम् अधिगमः इति। रटनं कृत्वा यदि विषयं स्मरणं कुर्वन्ति तर्हि सः अधिगमः न भवति। यदि कञ्चित् विषयम् अथवा कञ्चित् भाषां यदि रटनं कृत्वा यदि मुखे स्थापयामः चेत् तद् अस्माकम् अधिगमः न भवति। रटनेन अधिगमः न भवति। यथा बाल्यकाले वयं सरलार्थ प्रबन्धः, ओडियाभाषया सरलार्थः भवतु, प्रबन्धः भवतु, इङ्ग्लिश् भाषा एस्से भवतु, एतेषां रटनं कृत्वा मुखे स्थापयन्तः आसन्, तद् अधिगमः आसीत् वा? न। अधिगमः किं भवति नाम रटनं कृत्वा स्थापयामः चेत् भाषां तद् अधिगमः न वर्तते एव। यावत् अधितज्ञानं व्यवहारे प्रयोगं न भवति तावत् अधिगमः अभवत् इति न वक्तव्यं। यावत्पर्यन्तं वयं यत्किं पठितवन्तः तद् वयं व्यवहारे न कुर्मः, व्यवहारे न प्रदर्शयामः, तावत् अधिगमः अभवत् इति अपि वक्तुं वयं न शक्नुमः एव। इत्युक्ते अधितज्ञानस्य व्यवहारे प्रयोगः एव अधिगमः इति उच्यते सामान्यरूपेण। अर्जनं पुनश्च अधिगमविषये सामान्यप्रभेदं पश्यन्तु। अर्जनं, भाषा अर्जनं कथं भवति इत्युक्ते भाषा अर्जनं परिवारात् भवति, पुनश्च समाजात् भवति, दूरदर्शनात् अपि भवति एव। इतोपि आकाशवाणीतः अपि भवितुमर्हति, मित्रैशाकमपि भवितुमर्हति। भाषार्जनं विविधाः सोपानानि सन्ति एव तत्र, किन्तु मुख्यतः पश्यामः चेत् परिवारतः वयं भाषां स्वीकुर्मः, समाजात् भाषां वयं स्वीकुर्मः, दूरदर्शनात् अपि वयं भाषाम् अधिगमनं कुर्मः एव। तथैव अधिगमविषये पश्यन्तु। विद्यालयात् अधिगमः भवति नाम अधिगमः इत्युक्ते किम्? इदानीं वयम् ओडियाभाषां ज्ञातवन्तः, किन्तु ओडियाभाषा व्याकरणं वयं यावत् न जानीमः तावत् अपि अस्माकं भाषाज्ञानं प्राप्तम् अभवत् इति वक्तुं न पारयामः, अधिगमः अभवत् इति। यथा विगतवर्षे OSST मध्ये एकः प्रश्नः आसीत् एव, घरटी 2 वर्षे निर्माणं हल, 2 वर्षे शब्दस्य अधः एव रेखाङ्किता आसीत् एव। इदानीं बहुजनाः तत्र तृतीयविभक्ति इति स्थापितवन्तः, क्षम्यतां सप्तमीविभक्ति इति स्थापितवन्तः, किन्तु सम्यक् उत्तरं तत्र तृतीया आसीत् एव। अतः तेषाम् उत्कल नाम ओडियाभाषा मध्ये सम्पूर्ण अधिगमः अभवत् इति वक्तुं न पारयामः। कथनस्य अभिप्रायः अधिगमः कथं भवति नाम विद्यालयात् अधिगमः भवति भाषा, शिक्षकस्य मुखात् भाषा अधिगमः भवति, पुस्तकात् अपि भाषा अधिगमः भवति। अतः अधिगमार्थं विद्यालय, शिक्षक, पुस्तक, एते त्रयमार्गाः निर्दिष्टाः सन्ति एव।
भाषा एका अस्ति अर्जनसम्पर्के सामान्यरूपेण पश्यन्तु। भाषा एका अस्ति अस्माकम् अर्जितधनं भवति, न तु पैतृकधनम्। इत्युक्ते पश्यन्तु, वयं प्रयासं कुर्मः चेत् एकां नूतनां भाषामपि वयम् नाम किम् अर्जनं कर्तुं शक्नुमः। इदानीं भवन्तः बाल्यकाले चिन्तयन्तु एकवारं, बाल्यकाले मातृभाषा आसीत् ओडिया भाषा भवतः मुखे, तदुपरान्त नाम ओडिया भाषायाः परं शनैः शनैः भवन्तः हिन्दीभाषामपि अर्जनं कृतवन्तः। यदि कदाचित् कश्चन यदि मयूरभञ्जस्य जिल्लायाः समीपे भवतु अथवा बालेश्वरजिल्लायाः समीपे अथवा ब्रह्मपुरजिल्लायाः समीपे यदि कश्चन निवासं कृतवान् चेत् सः इतोपि नाम बङ्गालीभाषां कश्चन बालेश्वरसमीपस्य जनः अधीतवान्, अर्जनं कृतवान्। मयूरभञ्जस्य समीपस्य जनः सः झार्खण्डीभाषामपि अधीतवान्। कदाचित् नाम ब्रह्मपुरस्य समीपस्य जनः कदाचित् तेलुगुभाषामपि अर्जितवान्। अभिप्रायः एवमस्ति, भाषा अर्जितधनं भवति। अहं यावत् प्रयासं करोमि तावदेव मम भाषा अर्जनं भवति एव, पैतृकधनं नास्ति। मम पिता यदि चतस्रभाषासु दक्ष अस्ति, चतुर्षु भाषासु दक्ष तर्हि अहमपि चतुर्षु भाषासु दक्ष भविष्यामि, तथा नास्ति एव। तदर्थं मम कष्टं करणीयमेव, मम कार्यं करणीयं, नाम अर्जनं करणीयमेव। अनेन एव किं भवति, भाषाशुद्धता अस्माकं स्वयमेव भविष्यति। पैतृकधनम् एतत् नास्ति एव। तथैव शिशूनां भाषार्जनाय त्रयः मार्गाः सन्ति। यदि शिशवः यदि भाषाम् अर्जयितुम् इच्छन्ति तदर्थं त्रयः मार्गाः उद्दिष्टाः सन्ति। एकमस्ति अनुकरणं, द्वितीयम् अभ्यासं, तृतीयं भवति पुनरावृत्तिद्वारा। यदि शिशवः यदि भाषां नाम अर्जयितुम् इच्छन्ति तदर्थं मार्गत्रयः निर्दिष्टः। एकमस्ति अनुकरणम्, अनुकरणं कृत्वा ते भाषाम् अधिगन्तुम् अर्जयितुं शक्नुवन्ति। पितरौ यथा व्यवहरन्ति, ज्येष्ठभ्राता ज्येष्ठभगिनी अग्रजा यथा व्यवहरन्ति तथैव वयमपि नाम भाषाणाम् अर्जनं कर्तुं शक्नुमः एव। समाजपि पश्यामः, यदि परिवेशे यदि कदाचित् परिवारे अपि कदाचित् कश्चन यदि सामान्यत्रुटिः करोति भाषाकथनकाले, तदा तस्य पुत्रः अपि तथैव अशुद्धतां करोति एव। नाम यथा उत्कलप्रदेशे वयं पश्यामः एव, अधिकाधिकं किं भवति, प्रायः जनाः किं कुर्वन्ति, यकार पुनश्च जकार मध्ये प्रभेदं न जानन्ति, ब पुनश्च व एतयोः मध्ये प्रभेदं न जानन्ति। तस्य कारणं किम् अस्ति, परिवेशः समाजः एव, एतयोः द्वयमेव कारणं तस्य भवति एव। अनुकरणेन अभ्यासेन पुनरावृत्तिद्वारा एव भाषा अर्जयितुं वयं शक्नुमः एव। परवर्ती बिन्दुः अस्ति भाषा अर्जनसम्पर्के कश्चन बिन्दवः अस्ति। भाषार्जनम् एका प्राकृतिकप्रक्रिया भवति। एतदेकं प्राकृतिक अस्ति, नेचुरल् व्यवस्था अस्ति एव। यथा अचेतन अवस्थायामपि भाषा ग्रहणं भवति एव, अवचेतन अवस्थायामपि भाषार्जनं भवति। कदाचित् वयं निद्रायां भवामः तदापि केचन नाम अस्माकं मित्राणि यदि वार्तालापं कुर्वन्ति चेत् तदपि अस्माकं कर्णगह्वरे आगच्छति एव। कदाचित् वयं यदि हास्टेल् मध्ये निवसामः चेत् तथा ज्ञानं भवति। यदि अस्माकं मित्राणि अस्माकं प्रकोष्ठोपविश्य चर्चां कुर्वन्ति कदाचित् ततः अपि बिन्दुद्वयमपि अस्माकं कर्णगह्वरे एव आगच्छति। अतः अवचेतन अवस्थायामपि भाषार्जनं भवति एव। मातृगर्भे स्थित्वा अपि भाषार्जनं कृतवान् एव, विद्याम् अधीतवान् एव अभिमन्युः। भाषार्जनं निकटस्थपरिवेशात् समाजात् एव भवति। तत्र परिवेशसमाजे इन्क्लूड् भवति। अर्जनं कुतः भवति अधिकाधिकः, नाम समीपस्थपरिवेशात् पुनश्च समीपस्थसमाजात् एव भाषार्जनं भवति एव। तत्र परिवारः आगच्छति, समाजः अपि तत्रैव आगच्छति। भाषार्जनेन वयं कथनं भाषणं कुर्मः। यदि भाषाम् अर्जनं कुर्मः चेत् अस्माकं कथनम् इत्युक्ते भाषणप्रक्रिया एव चलति। भाषां यदि अस्माकम् अर्जनं भवति चेत् तेन किं भवति, अस्माकं भाषणं केवलं चलति, न तु अन्यकार्यं। भाषा अधिग्रहणार्थं पुस्तकस्य व्याकरणस्य आवश्यकता न भवति। यदि भाषाम् अर्जयितुं वयम् इच्छामः चेत् तदर्थं किम् आवश्यकं, व्याकरणपुस्तकस्य आवश्यकता नास्ति, व्याकरणस्य अपि आवश्यकता नास्ति। यथा भवन्तः द्रष्टुमर्हन्ति, केचन जनाः नाम प्रवासी भवन्ति, इत्युक्ते चेन्नै प्रति गच्छन् तत्र नाम एकमासम् अथवा 15 दिवसानि स्थित्वा तमिळ्भाषाम् अधिगच्छन्ति। केरलं प्रति गच्छन्ति प्रवासी श्रमिकरूपेण, तत्र 40 अथवा 50 रूप्यकाणि स्वीकृत्य कार्यं कुर्वन्ति। किन्तु नाम मासान्ते ते मलयाळं भाषा अपि व्यवहारं कर्तुम् अर्हन्ति एव। तदर्थं ते पुस्तकं पठन्ति वा व्याकरणशास्त्रं पठन्ति, नास्ति तथा कापि व्यवस्था। केवलं ते अनुकरणं कृत्वा एव भाषां वदन्ति। यथा संस्कृतभारते सम्भाषणवर्गं पश्यन्ति, 10 दिनानि जनाः गच्छन्ति, अनन्तरं संस्कृतेन भाषणस्य आरम्भं कुर्वन्ति।
न तु तत्र व्याकरणनियमस्य रटनस्य आवश्यकता अस्ति, पुस्तकानां पठने ते वदन्ति, ते केवलं भाषां पाठयन्ति, अनन्तरं तेषां मुखे स्वयं भाषा आगच्छति एव। अतः भाषा अधिग्रहणार्थम् इत्युक्ते अर्जनार्थं न तु पुस्तकस्य आवश्यकं, न तु व्याकरणस्य अपि आवश्यकं। नाम भाषा कस्य कस्य भाषया अर्जनं भवति? प्रारम्भिकसमये मातृभाषया अर्जनं भवति, द्वितीय स्थानीयभाषा इत्युक्ते यथा पश्यन्तु, ओडिशाप्रदेशस्य मातृभाषा अस्ति ओडिया, किन्तु सम्बलपुरं गच्छामः चेत् तत्रत्य स्थानीयभाषा अस्ति सम्बलपुरी। अतः अर्जनं कस्याः कस्याः भाषा भवति? प्रारम्भिकसमये बाल्यकाले मातृभाषा पुनश्च स्थानीयभाषा एव। इदानीम् अधिगमभाषा अधिगमः कथं भवति तदेकवारं सिंहावलोकनं कुर्मः। भाषा अधिग्रहणार्थं सततं प्रयासं करणीयं। यदि भाषां यदि भवन्तः अधिगमं कर्तुम् इच्छन्ति तदर्थं बहु प्रयासं करणीयमेव। भाषाशिक्षार्थं व्याकरणस्य आवश्यकता भवति। अधिगमनिमित्तं व्याकरणपुस्तकस्य आवश्यकं नित्यान्तं भवति। यदि व्याकरणपुस्तकं नास्ति चेत् तत्र अस्माकं किं लाभः अपि न भविष्यति। भाषा अधिगमार्थं व्याकरणपुस्तकस्य आवश्यकता भवति। यथा उक्तवान् एव, OSSTD मध्ये प्रश्नः एव आसीत्, ऐषमपि प्रश्नः आसीत् ओडियाभाषामध्ये प्रश्नमस्ति षण्ढकु पघानायि। एतद् नाम कस्यां विभक्त्याम् अस्ति एव, बहुजनाः द्वितीयम् इति स्थापितवन्तः, किन्तु सम्यक् भवति चतुर्थी इति तत्र निमित्तार्थे चतुर्थी तद् नियमानुसारम् एतत् सम्यक् भवति एव। अतः व्याकरणस्य नियमस्य अपि आवश्यकं भवति एव। भाषा अधिगमने वयं पठनं लेखनं कुर्मः। भाषां यदि वयं पठामः चेत् तेन किं भवति? वयं पठनं कुर्मः, पठामः, तेन अपि लेखनकार्यमपि अस्माकं प्रचलति एव। भाषा अधिगमार्थं पुस्तकं, विद्यालयः, पुस्तकस्य च आवश्यकता भवति। भाषां यदि वयम् अधिगन्तुम् इच्छामः तदर्थं पुस्तकस्य आवश्यकता अस्ति, विद्यालयमपि गन्तव्यं, शिक्षकस्य आवश्यकता अस्ति, अन्यथा अस्माकं भाषा अधिगमः न भवति एव। भाषा अर्जनं पुनश्च भाषा अधिगमः, एतयोः विषये चिन्तयामि। भवन्तः सर्वेषामपि नाम विषयः एव सम्यक् रूपेण संशयस्य निवारणम् अभवत् इति। मिलामः मित्राणि पुनः एकवारं नूतनसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं। सत्रं कथम् आसीत् अवश्यं सूचयन्तु कमेण्ट् बाक्स् मध्ये। धन्यवादः मित्राणि। नमस्कार मित्राणि, शुभसन्ध्या। भाषा अर्जनं पुनश्च भाषा अधिगमविषये सम्प्रति वयं चर्चां कुर्मः। CHT 2022